नमस्कारं करोति। ॐ क्रोधिन्यै स्वाहा, ॐ स्तंभै स्वाहा, ॐ मोहिन्यै स्वाहा। इष्ट देवताओं की आहुति देंगे। हाँ, हृदयक्षाय स्वाहा, ह्रीं सुराशक्ते स्वाहा, ॐ शिखाशक्ते स्वाहा, ह्रीं कवशक्ते स्वाहा, ॐ नेत्रशक्ते स्वाहा, अहं हस्तशक्ते स्वाहा। कामदेव जी की आहुतियां हैं। ॐ मनोभवाय स्वाहा, ॐ मंगलध्वजाय स्वाहा, ॐ कंदपर्णाय स्वाहा, ॐ मन्मथाय स्वाहा, ॐ कामदेवाय स्वाहा। नमस्कारं करोति। नमस्कार कर लीजिए। ॐ त्रवणे स्वाहा, ॐ शोणे स्वाहा, ॐ आकर्षणे स्वाहा, ॐ वशीकरणे स्वाहा, ॐ सम्मोहिने स्वाहा। अष्टशक्तियों की आहुतियां। ॐ शुभ्रवाय स्वाहा, ॐ भगाय स्वाहा, ॐ बक्सापते स्वाहा, ॐ ब्रह्मानाय स्वाहा, ॐ रत्नाय स्वाहा, ॐ रणकृष्णाय स्वाहा, ॐ रणमित्राय स्वाहा, ॐ ब्रह्मणे स्वाहा, ॐ महेश्वरे स्वाहा, ॐ कौमारे स्वाहा, ॐ वैष्णवे स्वाहा, ॐ बालाय स्वाहा, ॐ इंद्राय स्वाहा, ॐ चामुंडाय स्वाहा, ॐ महालक्ष्मी स्वाहा। ॐ रुद्रभैरवाय स्वाहा, ॐ चन्द्रभैरवाय स्वाहा, ॐ क्रोधभैरवाय स्वाहा, ॐ तन्भैरवाय स्वाहा, ॐ भीषणभैरवाय स्वाहा, ॐ शृङ्गारभैरवाय स्वाहा। नमस्कार स्वाहा। ॐ मलयपीठाय स्वाहा, ॐ कुन्नापीठाय स्वाहा, ॐ कुनान्दपीठाय स्वाहा, ॐ चौहारपीठाय स्वाहा, ॐ जालंधरपीठाय स्वाहा, ॐ मुकेतपीठाय स्वाहा, ॐ देवी कोटिपीठाय स्वाहा। नमस्कार करोति। 10 भैरवों की आहुतियां हैं। ॐ हेतुकाय स्वाहा, ॐ त्रिपुरान्तकाय स्वाहा, ॐ वेतालाय स्वाहा, ॐ अग्निजीवाय स्वाहा, ॐ कालान्तकाय स्वाहा, ॐ कपालाय स्वाहा, ॐ एकपालाय स्वाहा, ॐ मंगलाय स्वाहा, ॐ अर्केश्वराय स्वाहा। पुनः 10 दिक्पालों की आहुतियां हैं। ॐ इंद्राय स्वाहा, ॐ अग्ने स्वाहा, ॐ यमाय स्वाहा, ॐ नक्षत्राय स्वाहा, ॐ वर्णाय स्वाहा, ॐ वायवे स्वाहा, ॐ कुबेराय स्वाहा, ॐ ईशानाय स्वाहा, ॐ ब्रह्मणे स्वाहा, ॐ अनंताय स्वाहा। पुनः 10 दिक्पालों की आहुतियां। ॐ वज्राय स्वाहा, ॐ शक्तये स्वाहा, ॐ दंडाय स्वाहा, ॐ खड्गाय स्वाहा, ॐ पाशाय स्वाहा, ॐ अंकुशाय स्वाहा, ॐ गदाय स्वाहा, ॐ कृष्णाय स्वाहा, ॐ पद्माय स्वाहा, ॐ चक्राय स्वाहा। नमस्कारं करोति। बलि देवताओं की आहुतियां हैं। ॐ बटुकाय स्वाहा, ॐ योगिन्यै स्वाहा, ॐ क्षेत्रपालाय स्वाहा, ॐ गणेशाय स्वाहा, ॐ बसवे स्वाहा, ॐ सूर्याय स्वाहा, ॐ शिवाय स्वाहा, ॐ भूताय स्वाहा। स्वामी जी ॐ क्लीं ब्रह्म केवल्याय नमः स्वाहा, ॐ क्लीं बगलाय नमः स्वाहा, ॐ क्लीं ब्रह्मचारिणे नमः स्वाहा, ॐ क्लीं नित्यानन्दाय नमः स्वाहा, ॐ क्लीं नित्यसिद्धाय नमः स्वाहा, ॐ क्लीं नित्यरूपाय नमः स्वाहा, ॐ क्लीं निरामयाय नमः स्वाहा, ॐ क्लीं संहारिणे नमः स्वाहा, ॐ क्लीं महामायाय नमः स्वाहा, ॐ क्लीं कटाक्षंकारणे नमः स्वाहा, ॐ क्लीं कमलाय नमः स्वाहा, ॐ क्लीं विमलाय नमः स्वाहा, ॐ क्लीं नीलाय नमः स्वाहा, ॐ क्लीं दत्तक्रांति गुणाशुताय नमः स्वाहा, ॐ क्लीं मंगलाय नमः स्वाहा, ॐ क्लीं विजयाय नमः स्वाहा, ॐ क्लीं जयाय नमः स्वाहा, ॐ क्लीं सर्वमंगलकारणे नमः स्वाहा, ॐ क्लीं कामिन्यै नमः स्वाहा, ॐ क्लीं कामिन्यै नमः स्वाहा, ॐ क्लीं काम्याय नमः स्वाहा, ॐ क्लीं कामुकाय नमः स्वाहा, ॐ क्लीं कामचारिणे नमः स्वाहा, ॐ क्लीं कामप्रियाय नमः स्वाहा, ॐ क्लीं कामरताय नमः स्वाहा, ॐ क्लीं कामाय नमः स्वाहा, ॐ क्लीं कामस्वरूपिणे नमः स्वाहा, ॐ क्लीं कामाख्याय नमः स्वाहा, ॐ क्लीं कामाख्याय नमः स्वाहा, ॐ क्लीं कामाख्याय नमः स्वाहा, ॐ क्लीं। भक्त कामाख्याय नमः स्वाहा। ॐ क्लीं कामी ॐ क्लीं कामाय नमः स्वाहा। ॐ क्लीं काल्यै नमः स्वाहा। ॐ क्लीं कपाल्यै नमः स्वाहा। ॐ क्लीं कायकाय नमः स्वाहा। ॐ क्लीं कंसाय नमः स्वाहा। ॐ क्लीं कमलाकामाय नमः स्वाहा। ॐ क्लीं कैलासेश्वर वल्लभाय नमः स्वाहा। ॐ क्लीं कात्यायनाय नमः स्वाहा। ॐ क्लीं केशवाय नमः स्वाहा। ॐ क्लीं कर्णाय नमः स्वाहा। ॐ क्लीं कामकेली भोगे नमः स्वाहा। ॐ क्लीं क्रियाय नमः स्वाहा। ॐ क्लीं कृत्यै नमः स्वाहा। ॐ क्लीं कृतकाय नमः स्वाहा। ॐ क्लीं काष्ठाय नमः स्वाहा। ॐ क्लीं मथुराय नमः स्वाहा। ॐ क्लीं शिवाय नमः स्वाहा। ॐ क्लीं कालाक्षाय नमः स्वाहा। ॐ क्लीं कालिकाय नमः। ॐ क्लीं खेचरे नमः स्वाहा। ॐ क्लीं कामोत्तै नमः स्वाहा। ॐ क्लीं शुद्धशुद्धाय नमः स्वाहा। ॐ क्लीं शुद्राय नमः स्वाहा। ॐ क्लीं पराय नमः स्वाहा। ॐ क्लीं खडगस्ताय नमः स्वाहा। ॐ क्लीं खडगरताय नमः स्वाहा।